विनंती आहे, शिक्षकांचे मनापासून आभार। काही क्षणात अजून शाळा येतात असलेल्या पाहुण्यांना नम्र विनंती आहे की आपण पठणास प्रारंभ करणार आहोत। हॅलो, मुलींना विनंती आहे, या उजव्या बाजूच्या मुली जिथे कॅमेरा दिसतोय आपल्या हातातला पॅम्पलेट त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्तुतोऽसि नित्यम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसत्तल्लम्बोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तकण्डहानुसत्यम् लक्ष्मी अवत्वं माम् अवत्वं सच्चिदानन्दात्मिकीयोऽसि त्वं प्रत्यक्षम् ब्रह्मासि त्वं ज्ञानमयो विद्यातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तिक्रियात्मकः त्वान्वर्णाजं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तमनुस्वरूपम् तकारः पूर्वरूपम् अकारणवंशी निचुदत्तायत्री चण्डा गणपतिदेवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् वरदं हस्ते शास्त्रम् एकं ध्यायतो नित्यं स योगी योगिनां वरः नमो गणपतये नमो गणपतये नमः गणपतये नमस्ते असुरबोधराय एकदन्ताय विघ्ननाशाय मोरया त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वं चत्वारि वाक्पटानि त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयां बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धिः सैषानुगाय आशमङ्कुशधारिणं धरं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरी योगिनां वरः नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय शान्ति शान्ति। गणपति बाप्पा मंगलमूर्ति। For exclusive and insightful videos, subscribe to our new channel ABP Live Premium.